सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। दुर्भावः अनुचितः। एकदा कश्चन युवकः समुद्रतीरे वृक्षस्य अधः उपविश्य पार्श्वे स्थितं पेयं स्तोकम् अपिबत्। तस्य मूर्ध्नि हस्तं प्रसारयन्ती एका महिला तत्पार्श्वे आसीत्। कश्चन भद्रपुरुषः एतद् दृष्ट्वा चिन्तितवान्, अयं मद्यपः अस्ति। तस्य समीपे या स्थिता सा प्रेयसी गणिकास्त्री वा स्यात्। अवकाशसमये अत्र आगत्य पवित्रस्थानं दूषयति अयम्। ईदृशाय कार्याय अन्यानि स्थानानि किं न सन्ति इति। एवं चिन्तयन्तः तस्य चित्ते तस्य युवकस्य विषये दुर्भावः उत्पन्नः। तावता समुद्रात् रक्षत रक्षत इति शब्दः श्रुतः। तत्र प्रवहणे जातस्य छिद्रस्य कारणात् मज्जनसम्भावना आपतिता आसीत्। नौकास्थानां महान् चित्कारः श्रुतः। एतत् श्रुत्वा झटिति उत्थितः सः युवकः धावित्वा समीपस्थां लघुनौकाम् एकाम् आनीय समुद्रं प्रविष्टवान्। परित्राणकार्यं च आरब्धम्। एकैकशः हस्तावलम्बनम् अर्पयित्वा सः सर्वान् तीरम् आनीतवान्। भद्रपुरुषः अपि यथाशक्ति साहाय्यम् अकरोत्। युवकस्य व्यवहारं दृष्टवतः भद्रपुरुषस्य चिन्तनं परिवृत्तम्। आत्मनः क्लेशं प्राणापायं चापि अविगणय्य अयं जनः बहून् जनान् रक्षितवान् इति चिन्तयन् सः युवकाय साधुवादम् अर्पितवान्। तदा युवकस्य पार्श्वे स्थिता महिला वदत्, अयमस्ति अस्वस्थः। वायुपरिवर्तनाय आगतौ आवाम् अत्रैव समीपे निवसावः। अद्यत्वे अस्य स्वास्थ्ये विशेषप्रगतिः दृश्यते। अयं च तीरे उपवेशनम् आधिक्येन इच्छति। समये समये अनेन औषधं सेवनीयम्। अतः अहम् औषधम् अत्रैव आनीय ददामि इति। एषा का इति तं युवकम् अपृच्छत् भद्रपुरुषः। तदा सः युवकः अवदत्, एषा मम माता। एषा एव मां परोपकारपाठान् पाठितवती। सा वदति, अन्येषां कष्टकाले शक्तिम् अतिक्रम्य प्रवर्तनीयमिति। भद्रपुरुषः स्वस्य चिन्तनविषये लज्जाम् अनुभवन्, अहो मूर्खता मम! मया वृथा एतस्मिन् युवके दुर्भावः प्रदर्शितः। इतः परं मया अज्ञात्वा अन्यस्य विषये दुर्भावः न वहनीयः, पूर्वाग्रहः त्यक्तव्यः इति निश्चित्य ततः निर्गतवान्।